हरिः ओम्। Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Sriman Narayaneeyam, Dashakam 27, Shloka 1. दुर्वासाः दुर्वासाः सुरवनिता आप्तदिव्यमाल्यं, सुरवनिता आप्तदिव्यमाल्यं, दुर्वासासुरवनिताप्तदिव्यमाल्यं, दुर्वासासुरवनिताप्तदिव्यमाल्यं। शक्राय शक्राय स्वयम् उपदाय स्वयम् उपदाय स्वयमुपदाय स्वयमुपदाय तत्र भूयः तत्र भूयः। शक्राय स्वयमुपदाय तत्र भूयः, शक्राय स्वयमुपदाय तत्र भूयः। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः। नागेन्द्र प्रतिमृदिते नागेन्द्र प्रतिमुदिते शशापशक्रं शशापशक्रं, नागेन्द्र प्रतिमुदिते शशापशक्रं, नागेन्द्र प्रतिमुदिते शशापशक्रं। का क्षान्तिः का क्षान्तिः त्वत् इतर त्वत् इतर त्वदितर त्वदितर देवता अंशजानां देवता अंशजानां देवतांशजानां देवतांशजानां। का क्षान्तिस्त्वदितर देवतांशजानां, का क्षान्तिस्त्वदितर देवतांशजानां। नागेन्द्र प्रतिमुदिते शशापशक्रं का क्षान्तिस्त्वदितर देवतांशजानां। नागेन्द्र प्रतिमृदिते शशापशक्रं का क्षान्तिस्त्वदितर देवतांशजानां। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः। नागेन्द्र प्रतिमृदिते शशापशक्रं का क्षान्तिस्त्वदितर देवतांशजानां। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः। नागेन्द्र प्रतिमृदिते शशापशक्रं का क्षान्तिस्त्वदितर देवतांशजानां। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः। नागेन्द्र प्रतिमृदिते शशापशक्रं का क्षान्तिस्त्वदितर देवतांशजानां। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः। नागेन्द्र प्रतिमृदिते शशापचक्रं का क्षान्तिस्त्वदितर देवतांशजानां।